ओम शुक्लं वरदरं विष्णुं वदिवरदं चतुर्भुजं मुखं ध्यायेत् सर्वविघ्नोपशान्तये। ओं भूः ममोपात्तानमस्तां दुरिरक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते अङ्घ्रियुगं स्मरामि शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतपराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पाले जम्बुद्वीपे भारतवर्षे भरतकण्ठे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिरट्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ मिथुनमासे शुक्लपक्षे पौर्णमास्यायां शुभतिथौ वासरः भृगुवासरयुक्तायां ज्येष्ठा नक्षत्रयुक्तायां शुभनक्षत्रानुभयोगानुभकरणे एवं गुणविशेषेण वरिष्ठायाम् अस्यां वर्तमानायां शोभातिथौ अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महती संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु पशुपक्षी मृगादि योनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषेण इदानीन्तनमानुष्ये द्विजजन्मविशेषं प्राप्तवतः आसेतु हिमाचलान्तर्वर्तिनां सर्वेषां भारतीयानां सर्वेषां क्षेमस्थैर्यधैर्यभयशौर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्माधिं चतुर्विध फलपुरुषार्थसिद्ध्यर्थं सिद्धराजाङ्गसिद्ध्यर्थं लक्ष्मीनारायणप्रसासिद्ध्यर्थं शतदशमहाविष्णुप्रसासिद्ध्यर्थं आजदेवता नक्षत्रदेवता प्रसासिद्ध्यर्थं ये तेषां प्रसादेन इष्टकाम्यार्थसिद्ध्यर्थं श्रीभगवद्गीता अष्टादश अध्याय श्लोकपूजाय होमकर्म करिष्यामः। ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद्विनेमदस्वरशोभेन आवह सवध्यामहास्य विष्णाचलस्य योनिमदलस्य विवह देववस्य विदत्पुणात्वच्चित्रेण पवित्रेण वसः सूर्यस्य रश्मिभिः कूर्चाद्रैरात्मशान् भवनान् सिद्धिकर्मनिधानिनः त्वामर्पयामि कुम्भे सिन्धाफल्यं वरकर्मणि वृक्षराजतमद्भूताः स्वाहाया पल्लवध्वजः युष्मान् कुम्भे सर्पयामि सर्वदा भावनद्दले नालिकेन समद्भूतत्वनेत्रकरम्बिका शिखयादरिहं सर्वं भावं भीनाञ्जमेन स्वाहेरत्नानि साभिषेषु वादितविदाभरः तं भावं चित्रमीः इमं मे वरुणश्रुधीहमद्यानि वृणया वामवस्य राजके तत्त्वायाभिब्रह्मणा वन्दमानः प्रदासाः स्थे यजमानो हदर्दिः आहेडमानो वरुणेह बौद्धिर्जनं समाहनाय प्रमोढे भूस्वरं येषु कुम्भेण नगरतीर्थाधिपतिं श्रीवरुणं ध्यायामि वरुणमावाहयामि वरुणं कीटमासनं वरुणाय नमः नगरादने स्वच्छितं सहस्रनीर्घा वरुणः सहस्राक्षसहस्रवाले सभामिं विश्वतो भूत्वा अत्यरिक्तजटाङ्गुरां हिरण्यवर्णां धरणीं सुवर्णरजनश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो हवामः अस्मिन् मण्डले लक्ष्मीनारायणं ध्यायामि आवाहयामि प्रणोदेवी सरस्वती वाणीभिर्वाजिनीवते धीनामभिद्रियवतु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। अस्मिन् कुम्भे रुद्राग्नि सरस्वती स्वरूपिणीं त्रिगुणात्मिकां ललितापरमेश्वरीं ध्यायामि आवाहयामि कृष्णाय गोविन्दाय गोपीनवल्लभाय पदाय पदावरुढाय परमात्मने पराक्रममन्त्रयन्त्रमुढाष्ट्रहस्राणि रमङ्गलमङ्गलमत्योर्मोदे वर्णमाधनवदे महासकलशनाय धीत्रे द्वारामरीराय हनुमदिक्षोभनगराय ब्रह्मणे परञ्ज्योतिषे स्वाहा सुदर्शनमहाविष्णुं ध्यायामि अस्मिन् कुम्भे आर्द्रा नक्षत्रदेवतां रुद्रं ध्यायामि आवाहयामि अनुराधा नक्षत्रदेवतां मित्रं ध्यायामि आवाहयामि सपरिवार सर्वाभ्यो देवताभ्यो नमः
सिंहासनं समर्पयामि पादयोः पाद्यम् अर्घ्यं समर्पयामि आचमनीयं समर्पयामि भूर्भुवस्सुः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि वस्त्रार्थनेज्ञोपवीताभरणार्थं पुष्पाणि समर्पयामि दिव्यपरिमलगन्धां धारयामि उपरि हरिद्रा कुङ्कुमं समर्पयामि अक्षतां समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि वरं वरुणाय नमः वरं प्रजेतवे नमः वरं सरोमिने नमः वरं अभाम्बरजे नमः वरं मकरवाहनाय नमः वरं तीर्थराजाय नमः वरं जनाधिपतये नमः वरं वरुणाय नमः वरं अच्युताय नमः वरं अनन्ताय नमः वरं गोविन्दाय नमः वरं केशवाय नमः वरं नारायणाय नमः वरं माधवाय नमः वरं गोविन्दाय नमः वरं विष्णवे नमः वरं मधुसूदनाय नमः वरं त्रिविक्रमाय नमः वरं वामनाय नमः वरं श्रीधराय नमः वरं ऋषिकेशाय नमः वरं पद्मनाभाय नमः वरं दामोदराय नानाविधमणिमणपत्रपुष्पाणि समर्पयामि ॐ पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्धतामि भगवद्गीते भवद्वेषिणीम् ॐ श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेशः पृथक् केशिनिषूदनः। ॐ ह्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। श्रीभगवान् उवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। ॐ ह्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। त्याज्यं दोषवदित्येके कर्म प्राहर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यम् इति चापरे। ॐ ह्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्रः त्रिविधः सम्प्रकीर्तितः। ॐ ह्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। दुःखम् इत्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। कार्यम् इत्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी
सत्यागीत्यभिधीयते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्कृतबुद्धित्वात् न स पश्यति दुर्मतिः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा सर्वभूतेषु येनैकं भावम् अव्यक्तीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा पृथक्त्वेन तु यज्ञानं नानाभावान् पृथाद्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तम् अहैतुकम् अतत्वार्थवदल्पं च तत्तामसम् उदाहृतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अपलप्रेप्सुना कर्म यत्तत् सात्विकम् उच्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसम् उदाहृतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा अनुबन्धं क्षयं हिंसाम् अनवेक्ष च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा मुक्तसङ्गो नहं वादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा रागी कर्मफलप्रेप्सुः लुब्धो हिंसामकोषिचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा आयुक्तः प्राकृतस्तब्धः षटो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा प्रवृत्तिं च निवृत्तिं च
कार्याकार्ये भयाभये बन्धं मोक्षं च यया वेत्ति बुद्धिः सा पार्थ सात्विकी ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यया धर्मम् अधर्मं च कार्यं चाकार्यमेव च अयतावत् प्रजानाति बुद्धि सा पार्थ राजसी ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा अधर्मं धर्मम् इति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्याः धृतिः सा पार्थ सात्विकी ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलकाङ्क्षी धृती सा पार्थ राजसी ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाः धृती सा पार्थ तामसी ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासात् रमते यत्र दुःखान्तं च विगच्छति ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यत्तदग्रे विषमिव परिणामे मृतोमवम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विषम् इव तत्सुखं राजसं स्मृतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तम् तत्तामसमुदाहृतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिर्जैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा ब्राह्मणक्षत्रियाविषां शत्रूणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवेर्गुणैः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा शमो तपस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा कृषि गौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्तमं कर्म शूद्रस्यापि स्वभावजम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विदन्ति शत्रुणो ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तवभ्यक्ष्य सिद्धिं विन्दति मानवः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भस्वाहा सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण
धूमेनाग्निरिवावृताः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा आसक्तबुद्धिः सर्वत्र जितात्मा विगतस्फुरः नैष्कर्म्यासिद्धिं परमां सन्न्यासेनाधिगच्छति ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या पराम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो व्युदस्य च ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा विविक्तसेवी लग्वाशी यतवाकाय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्मभूयाय कल्पते ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा भक्त्या माम् अभिजानाति यावन्यशास्ति तत्त्वतः ततो मां त्वतो ज्ञात्वा विशते तदन्नतरम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा सर्वकर्माण्यपि सदा कुर्वाणो मध्यव्याश्रयः मत्प्रसादात् अवाप्नोति शाश्वतं पदमव्ययम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगाम् उपाश्रित्य मच्चित्तः सततं भव ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वम् अहङ्कारात् न श्रोष्यसि विनङ्क्षसि ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा यदङ्कारमाश्रित्य न योच्य इति मन्यसे मिथ्यैष व्यवसायास्ते प्रकृतिस्त्वां नियोक्ष्यति ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा स्वभावजेन कौन्तेय निबन्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा ईश्वरः सर्वभूतानां हृदेशेऽर्जुन तिष्ठति भ्रामयत् सर्वभूतानि यन्त्रारूढानि मायया ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदक्षेषण यत्तेजसि तथा कुरु ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः ॐ श्रीं ह्रीं क्लीं
सहस्रारहं भट् स्वाहा इदं ते नातपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा यदिमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत् संशयः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा अद्येष्यते च य इमं धर्म्यं स्वादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा श्रद्धावान् अनसूयश्च शृणुयदापि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा कच्चित् एतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् अज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः स्वादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा व्यासप्रसादात् श्रुतवान् एतद्गुह्यतमं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा राजसंस्मृत्य संहृत्य स्वादम् इमम् अद्भुतम् केशवार्जनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा तच्च संवृत्य संवृत्यः रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा श्रीकृष्णाय गोविन्दाय गोविन्दवल्लभाय पराय परमपुरुषाय परमात्मने धर्ममन्त्रयन्त्रौषधसहस्राय मङ्गलं गणत्यारोदयोदया नमो भगवते महासुदर्शनाय धापरीलाय सर्वनिष्ठवराय भट्ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ श्रीं ह्रीं क्लीं सहस्रारहं भट् स्वाहा। ॐ अच्युताय नमः। ॐ अनन्ताय नमः। ॐ गोविन्दाय नमः। ॐ केशवाय नमः।
वरदराय नमः वरं पद्मनाभाय नमः वरं दामोदराय नमः वरं विद्ये नमः वरं विद्ये नमः वरं विद्याये नमः वरं सर्वभूतहितप्रदाये नमः वरं शुद्धाये नमः वरं विभूत्यै नमः वरं सुरभ्ये नमः वरं परमात्मयाये नमः वरं वाजे नमः वरं पद्मालयाये नमः वरं पद्माले नमः वरं शशये नमः वरं स्वाहाले नमः वरं सुधाले नमः वरं सुधाले नमः वरं धन्याले नमः वरं हिरण्मये नमः वरं लक्ष्मे नमः वरं नित्यकृष्णाले नमः वरं विभावर्ये नमः वरं अधिक्ये नमः वरं दित्ये नमः वरं दीप्ताले नमः वरं वसुधाले नमः वरं वसुधारिण्ये नमः वरं कमलाले नमः वरं गान्धाले नमः वरं कामाक्षे नमः वरं राजसंभवाले नमः वरं अनुग्रहप्रदाले नमः वरं बुद्धये नमः वरं अघाले नमः वरं हरिवल्लभाले नमः वरं अशोभाले नमः वरं अमृताले नमः वरं दीप्ताले नमः वरं भवरागविनाशिन्ये नमः वरं धर्मनिलयाले नमः वरं करुणाले नमः वरं ब्रह्मात्रे नमः वरं पद्मप्रियाले नमः वरं पद्महस्ताले नमः वरं पद्माक्षे नमः वरं पद्मसुन्दरिके नमः वरं पद्माभ्रमाले नमः वरं पद्ममध्ये नमः वरं पद्मनाभप्रियाले नमः वरं रमाले नमः वरं पद्ममालाधराले नमः वरं देव्ये नमः वरं पद्मिन्ये नमः वरं पद्महन्धिन्ये नमः वरं पुण्यगन्धाले नमः वरं सुप्रसन्नाले नमः वरं प्रसादाभिमुख्ये नमः वरं प्रभाले नमः वरं चन्द्रमलाले नमः वरं चन्द्राले नमः वरं चन्द्रशकोदत्ये नमः वरं चतुर्भुजाले नमः वरं चन्द्ररूपाले नमः वरं इन्दिराले नमः वरं इन्दुशेखराले नमः वरं महाफलादधन्ये नमः वरं पुष्टे नमः वरं शिवाले नमः वरं शिवहर्ये नमः वरं सत्ये नमः वरं विनाले नमः वरं विश्वजन्ये नमः वरं पुष्टे नमः वरं दारिद्र्यहासिन्ये नमः वरं प्रेमविस्तरण्ये नमः वरं शान्ताले नमः वरं विक्रमाल्याम्बराले नमः वरं श्रिये नमः वरं भास्कर्ये नमः वरं विक्रजयाले नमः वरं वरारोहाले नमः वरं यशस्विन्ये नमः वरं वसुन्धराले नमः वरं पुराणाङ्गाले नमः वरं हरिण्ये नमः वरं हेममालिन्ये नमः वरं धनधान्यहर्ये नमः वरं सिद्धये नमः वरं त्रैणसौम्याले नमः वरं शुभप्रदाले नमः वरं परमेश्वरानन्दाले नमः वरं वरलक्ष्मे नमः वरं वशप्रदाले नमः वरं शुभाले नमः वरं हिरण्यप्राहाराले नमः वरं समुद्रतनयाले नमः वरं जयाले नमः वरं मन्दराले नमः वरं देव्ये नमः वरं विष्णुवक्षस्थलस्थिताले नमः वरं विष्णुपत्न्ये नमः वरं प्रसन्नाक्षे नमः वरं नारायणसमास्थिताले नमः वरं दारिद्र्यध्वंसिन्ये नमः वरं देव्ये नमः वरं सर्वोपद्रवहारिण्ये नमः वरं नवरत्नाले नमः वरं महाकाल्ये नमः वरं ब्रह्मविष्णुदेवात्मयाले नमः वरं विकारज्ञानसम्पन्नाले नमः वरं भुवनेश्वर्यै नमः दुर्गाश्वरीश्वरविन्ये त्रिगुणात्मिकायै श्रीरजपरमेश्वर्यै नमः लक्ष्मीनारायणाभ्यां नमः शुद्धमहाविष्णवे नमः शबरिमलपुण्यदेवताभ्यो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि ॐ पूर्णाहुतिमद्धमाञ्जहाति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामे भट्टतिष्ठते सप्तमे अग्ने समिधः सप्तजिह्वाः सप्तहृदयः सप्तधामप्रियाणि सप्तहोत्राः सप्तधात्वायजन्ति शब्दयो देवावृणस्वाघृतेन स्वाहा सपरिवारेश्वराभ्यो देवताभ्यो नमः योजितं गजाभिधानमङ्गलं दीपं त्रैलोक्यनिरावहम् दिव्यमङ्गलदीपं प्रदर्शयामि धूपदीपानन्दरमादरणीयं समर्पयामि भूर्भुवः स्वाहा देवालयप्रदपादं प्राहत्येन परिषिञ्चयामि अमृतं भवतो सहस्रणमदेवो प्राणाय स्वाहा अपानाय स्वाहा ध्यानाय स्वाहा प्राणाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा सपरिवाराभ्यो देवताभ्यो नमः सपरिवार सर्वाभ्यो देवताभ्यो नमः सद्गुरवे नमः लक्ष्मीनारायणाभ्यां नमः क्षीरवायनालिकेरगन्धद्वयं कलीफलानि निवेदयामि मध्ये मध्ये अमृतवाणीयं समर्पयामि राजमनीयं समर्पयामि भूर्भुवः स्वाहा भूमिफलानां भ्रमणं निवेदयामि
श्रीमन्नारायणाधिराजाय प्रसंज्ञदाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः तमेव भान्नमनभानि हरभन्नस्य भानाधर्मवीरं विधाति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् शोयार्थं दिव्यमङ्गलकर्पूरनीराजनदीपं सुन्दरजयामि आचमनीयं समर्पयामि रक्षां धारयामि ॐ हरां भुजगनयनं पद्मनाभं सुरेशं विश्वागारं गगनसदृशं मेघवर्णं सुधाङ्गम् लक्ष्मीकान्तं कमलनयनं ज्योतिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेधज्ञां वेदकौशेयवासं श्रीवत्सार्धं कौस्तुभोद्भासितार्धं पुण्योपेरं पुण्डरीकाजटाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे सर्वजिष्णवे प्रशङ्कचक्रं जगेरकुण्डलं सवेरवस्त्रं धरशेखभेक्षणं सनहारवक्षः नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्यामामाजुदाक्षमङ्कृतम् चन्द्रारणं चतुर्बाहुं श्रीवत्साङ्गिराक्षसं रुक्मणीहत्यभामाभ्यां शरीरं कृष्णमाश्रये भावानि जन्मान्तरकृतानि च तानि विनश्यन्ति प्रदक्षिणपदे पदे निकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि त्वां प्रसीद पुरुषोत्तमा अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दना देवं कंसजानोरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं सर्वाभ्यो देवताभ्यो पुष्पं समर्पयामि स्वर्णपुष्पं समर्पयामि प्रदक्षिणप्रार्थनमस्काराः समर्पयामि यज्ञमयनन्ददेवा धर्माणि प्रथमान्यासन्ने विहराहं महिमानस्य सन्दे यत्र पूर्वे साध्या सन्ति देवाः गणेभ्यः परिवार सर्वादेवताः स्थानं प्रतिष्ठा भजामि क्षेमाय पुनराय गमनाय च सिन्नस्नाद्यैमलादिव भोगं पवित्रे देवाज्यम् आपश्यन्धन्नमेन सह भूर्भुवस्सुभ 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 सर्वानिष्टशान्तिरस्तु अकामृत्युहरणं धर्मव्याधिवारणं नमस्तपामभ्येदनं परिवार सर्वादेवताः अनन्तरभूतोदरं पावनं शुभम् इन्द्रस्तोमेन पञ्चतरेण मध्यमिदं वादेन सहरेण रक्षा साङ्ग्रहण्येष्ट्यायजते इमां जनदानं सङ्गृह्णानीति द्वादशरत्नीरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वैमुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदस्वमेतत्समृद्ध्यै